अधिकाञ्चिकेलिलोलैः अखिलागमयन्त्रतन्त्रमन्त्रमयैः अतिशीतं मम हृदयं विषमशरद्रोहि जीवनोपायैः नन्दति मम हृदि काचन मन्दिरयन्ती निरन्तरं काञ्चीम् इन्दुरविमण्डलकुचा बिन्दुवियन्नादपरिणता तरुणी शम्पालता सवर्णं सम्पादयितुं भवज्वरचिकित्सां लिम्पामि मनसि किञ्चन कम्पातटरोहि सिद्धभैषज्यम् अनुमितकुचकाठिन्याम् अधिवक्षः पीठमङ्गजन्मरिपोः आनन्ददां भजेताम् आनङ्गब्रह्मतत्त्वबोधिसिराम् ऐक्षिपाशाङ्कुशधरहस्तान्तं विस्मयार्हवृत्तान्तम् अधिकाञ्चिनिगमवाचां सिद्धान्तं शूलपाणिशुद्धान्तम् आहितविलासभङ्गीम् आब्रह्मस्तम्भशिल्पकल्पनयाम् आश्रितकाञ्चीमतुलाम् आद्यां विस्फूर्तिमाद्रिये विद्याम् मूकोऽपि जटिलदुर्गति शोकोऽपि स्मरति यः क्षणं भवतीम् एको भवति स जन्तुः लोकोत्तरकीर्तिरेव कामाक्षी पञ्चदशवर्णरूपं कञ्चन काञ्चीविहारधौरेयं पञ्चशरीयं शम्भोः वञ्चनवैदग्ध्यमूलमवलम्बे परिणतवतीं चतुर्धा पदवीं सुधियां समेत्य सौषुम्णीं पञ्चाशदर्णकल्पिता पदशिल्पां तां नमामि कामाक्षीम् आदिक्षन्मम गुरुराड् आदिक्षान्ताक्षरात्मिकां विद्यां स्वादिष्टचापदण्डां नेदिष्टामेव कामपीठगताम्।